अपरेयमितस्त्वन्याम् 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 प्रकृतिं विद्धि मे पराम् प्रकृतिं विद्धि मे पराम् प्रकृतिं विद्धि मे पराम् जीवभूतां महाबाहो जीवभूतां महाबाहो जीवभूतां महाबाहो ययेदं धार्यते जगत् ययेदं धार्यते जगत् ययेदं धार्यते जगत् अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम् अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम् अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम् जीवभूतां महाबाहो ययेदं धार्यते जगत् जीवभूतां महाबाहो ययेदं धार्यते जगत् जीवभूतां महाबाहो ययेदं धार्यते जगत् अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम् जीवभूतां महाबाहो ययेदं धार्यते जगत् अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम् जीवभूतां महाबाहो ययेदं धार्यते जगत् अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम् जीवभूतां महाबाहो ययेदं धार्यते जगत्।